नमस्काराः सुहृदः। अद्य सिद्धान्तकौमुद्याः वादिप्रकरणपाठे 53-अधिकशततमः पाठः प्रारभ्यते। विगते पाठे वनु च नोच्यते इति पर्यन्तं धातूनां रूपाणि उक्तानि। तत्र नोच्यते इत्यस्य तथैव अर्थः करणीयः इति उक्तम्। यथा कगे नोच्यते इत्यत्र उक्तम्, अर्थात् अस्य धातोः अत्र क्रियाविशेषरूपः अर्थः नोच्यते, किन्तु क्रियासामान्यम् अर्थः। तस्य वनति इत्यादि रूपाणि अपि उक्तानि। लटि वनति, लिटि ववन ववनतु ववनुः, अग्रे वनिता वनिष्यति, वनतु अवनत्, वनेत् वन्यात्, अवनीत् अवानीत् अवनिष्यत् इति। तत्र यदि कश्चन पृच्छेत् यत् तनादिगणे पठितः यः वनु याचने इति धातुः तस्यैव धातोः अयं घटादौ मित्वार्थम् अनुवादः वर्तते। अयम् अपूर्वः धातुः नास्ति। तानादिकात् वनुयाचने इति धातोः पृथक् अयं धातुः नास्ति, स एव धातुः अस्ति। मित्वार्थम् अत्र अनुद्यते स धातुः। तदा तु तनादिगणे यानि रूपाणि भवन्ति सर्वेषु लकारेषु तानि एव रूपाणि अस्यापि भवेयुः। शब्दविकरण विशिष्टानि भवादिगणे पठितत्वात् वनति इत्यादि रूपाणि कथं स्युः? अवगम्यते प्रश्नः? यदि तनादिकस्य अयम् अनुवादः तर्हि सर्वेषु दशसु लकारेषु तनादिगण पठितस्य यानि रूपाणि तानि एव अस्य रूपाणि। तर्हि अत्र पाठः किमर्थः? तो मित्वार्थं तस्य अनुवादः। मित्वात् ह्रस्वो भवति णिचि परे उपधायाः मितां ह्रस्वः इत्यनेन। तेन अत्र पाठस्य फलम् अस्ति प्रबनयति इत्यत्र सोपसर्गस्य वनुधातोः णौ मितां ह्रस्वः इति उपधा ह्रस्वः। अनुपसर्गस्य तु विकल्पेन वक्ष्यते। मित्वं विकल्पेन भवति उपसर्गरहितस्य। अग्रे गणसूत्रम् आयास्यति। ग्ला स्ना वनु वमां च। तेन वनधातोः अनुपसर्गस्य मित्वं विकल्पेन भवति। अतः सोपसर्गस्य उदाहरणं दत्तं। सोपसर्गस्य नित्यं भवति। प्रवनयति इत्यत्र मित्वेन ह्रस्वार्थम् अत्र पाठः अस्ति। अत्र वनति इत्यादि रूपाणि न स्युः। कथम् उक्तानि तानि रूपाणि? यदि कश्चित् तथा आशंकेत तर्हि तस्याः आशंकायाः समाधानाय उक्तं ग्रन्थे वनु इति अपूर्व एवायं धातुर् न तु तानादिकस्य अनुवादः। घटादिगणे योऽयं धातुः वनु च नोच्यते अयं तानादिकस्य अनुवादः नास्ति। तस्मात् धातोः पृथक् अयम् अपूर्वः भिन्नः धातुः वर्तते। अतः अस्य भवादि गणपठितत्वात् शपि विकरणे वनति इत्यादि रूपाणि सिद्ध्यन्त्येव। यदि तस्य अनुवादः स्यात् तदा तानि एव रूपाणि स्युः। अत्र वनति इत्यादि रूपाणि न स्युः। परन्तु अयं तस्य अनुवादो नास्ति, अपूर्वः धातुः अस्ति। अतः शपि विकरणे वनति इत्यादि रूपाणि भवन्त्येव। तत्र यदि प्रमाणं जिज्ञास्येत
वनुयाचने इति तानादिकस्य अयम् अनुवादो नास्ति किन्तु अपूर्व एव धातुः अस्ति अत्र किं प्रमाणं तत्र प्रमाणम् अपि उपन्यस्तम् उदित करण सामर्थ्यात् अयम् अनुवादो नास्ति अपूर्वः एव धातुरस्ति अत्र प्रमाणम् उपन्यस्यते उदित करण सामर्थ्यात् वनु च नोच्यते अयम् धातुः उदित पठितः तनादौ अपि वनुयाचने इति उदित पठितः अस्ति यदि तस्यैव अयम् अनुवादः स्यात् तर्हि अस्य उदितकरणम् आवश्यकं न भवेत् तेनैव उदित्वेन अस्यापि उदित्वफलं लब्धं स्यात् तेन ज्ञायते तेन उदितकरणेन ज्ञायते यत् अयं तानादिकस्य उदितः वनुयाचने इत्यस्य अनुवादो नास्ति अपितु स्वतंत्र एव धातुरस्ति पृथगेव धातुरस्ति तस्मात् वनति इत्यादीनि यानि रूपाणि उक्तानि तानि सर्वाणि सम्यक् सन्ति अग्रे शरणीयम् प्रवनयति इति उदाहरणं दत्तमेव उपसर्गपूर्वकस्य यतो हि अनुपसर्गस्य विकल्पे न भवति अनुपसृष्टस्तु मित्व विकल्पो वक्ष्यते अनुपसृष्टस्य अर्थात उपसर्गरहितस्य केवलस्य बनधातोः मित्वं विकल्पे न भवति ग्ला स्ना वनु वमां च इति सूत्रेण अतः अनुपसर्गस्य उदाहरणम् अत्र न दत्तम् अग्रे धातुरस्ति ज्वल दीप्तौ दीप्तौ अर्थे अयं ज्वल धातुः वर्तते णौ प्रत्ययार्थं पठिष्यमाण एवायं मित्वार्थम् अनूद्यते अयं धातुः अनुदितः अस्ति अनुवादः अस्ति अग्रे आयास्यति धातुः ज्वल दीप्तौ इत्येव कुत्र ज्वलादिगणे अस्मात् एव धातोः ज्वलादिगणः भवति ज्वलादिगणे तस्य पाठः किमर्थः अस्ति णौ प्रत्यय विधानार्थं वर्तते केन विधीयते णौ प्रत्ययः ज्वलति ज्वलिति कसन्तेभ्यो नः इति सूत्रेण तत्र सूत्रे इति शब्दः आद्यार्थको वर्तते ज्वलिति अर्थात ज्वलादि ज्वलादयः ये कसन्ताः कस धातु पर्यन्ताः ज्वल धातुम् आरभ्य कस धातुं यावत् यावन्तो धातवः सन्ति ते ज्वलादयः सन्ति तेभ्यः णः प्रत्ययो भवति विकल्पेन णौ प्रत्यय पक्षे उपधा वृद्धौ ज्वालः इति रूपं भवति णौ प्रत्ययाभावे अचि प्रत्यये ज्वलः इत्यपि रूपं भवति रूपद्वयं सिद्ध्यति ज्वालः ज्वलः तदर्थं ज्वलादिगणे ज्वलदीप्तौ इत्यस्य पाठः अस्ति तस्यैव धातोः अत्र घटादिगणे ज्वलदीप्तौ इति पाठः अनुवादः अस्ति मित्वार्थं मित्संज्ञा विधानार्थं येन अणौ उपधायाः ह्रस्वः सिद्ध्येत् उदाहरणं मित्वस्य प्रज्वलयति अस्यापि प्र इति उपसर्ग पूर्वकस्य उदाहरणं दत्तं यतो हि अनुपसर्गस्य ज्वल धातोः अपि तथैव विकल्पेन मित्वं भवति यथा वनु धातोः विषये विकल्पेन मित्वम् उक्तं तत्र ज्वल धातोः अनुपसर्गात् विकल्पेन मित्व विधानार्थं गणसूत्रं पृथक् वर्तते ज्वल वल मल एक धातु अन्य अपि वर्तते ज्वल वल मल किमस्ति अग्रे अग्रे आयाति
द्रष्टुं शक्यते गणसूत्रं ज्वल हुवल हुमल चत्वारः धातवः सन्ति तत्र गणसूत्रे इदमस्ति ज्वल हुवल हुमल नमामनुपसर्गाद् वा नम धातुः अपि अस्ति इदं गणसूत्रम् अस्ति किं ज्वल हुवल हुमल नमाम अनुपसर्गात् वा अनुपसर्गात् उपसर्गरहितात् ज्वलादेः धातोः किं भवति णौ मित्वं विकल्पेन भवति अतः सोपसर्गस्य उदाहरणं दत्तं प्रज्वलयति अनुपसर्गस्य तु ज्वलयति इत्यपि भवति ज्वालयति इत्यपि भवति रूपद्वयं भवति भवतु रूपाणि तु अग्रे पठिष्यमाणस्यापि अत्र घटादौ पठितस्यापि लडादिषु लकारेषु समानानि एव भवन्ति अत्रैव वदन्तु तानि रूपाणि ज्वलति जज्ज्वाल जज्ज्वलतु जज्ज्वलुः ज्वलिता ज्वलिष्यति ज्वलतु अज्वलत् ज्वलेत् ज्वल्यात् अज्वालीत् नित्यं वृद्धि केन अतोल्रान्तस्य इति सूत्रेण अकार समीपवर्ती लकारो वर्तते अतः तस्य उपधायाः अकारस्य नित्यं भवति वृद्धिः अज्वालित इति एकमेव रूपं भवति लृङि अज्वलिष्यत् अग्रे हुवल हुमल चलने चलने अर्थे एतौ धातु स्तः अनयोरपि धातवोः उक्तेनैव गणसूत्रेण ज्वल हुवल हुमल नमामनुपसर्गाद् वा तत्र हुवल धातुः अपि वर्तते हुमल धातुः अपि वर्तते तो अनुपसर्गात् हुवल हुमल इति द्वयोरपि धातवोः किं भवति विकल्पेन भवति मित्वम् उपसर्गात् परस्य तु नित्यं भवति मित्वम् अतः एव सोपसर्गस्य उदाहरणं दत्तं प्रहुवलयति प्रमलयति लडादिषु लकारेषु निजरहितस्य रूपाणि लटि वलति हुमलति लिटि जहुवाल जहुवलतु जहुवलुः मल धातोः जहमाल जहमलतु जहमलुः लुटि वलिता मलिता लिटि वलिष्यति मलिष्यति लोटि वलतु मलतु लङि अहुवलत अहमलत विधिलिंगी वलेत मलेत आशीर्लिंगी वल्यात मल्यात लुङि अहुवालीत अहमालीत नित्यं वृद्धि लृङि अहुवलिष्यत अहमलिष्यत अग्रे स्मृ आध्याने ह्रस्व ऋकारान्तः ह्रस्वान्तः स्मृ धातुः वर्तते आध्याने अर्थे अग्रे स्मृ चिन्तायाम् आगमिष्यति चिन्तायाम् अर्थे पठिष्यमाणः यः धातुः स्मृ धातुः अयं तस्यैव अनुवादः वर्तते मित्वार्थम् अत्र घटादि पाठेन मित् भवति तत्र घटादौ न पठितः घटादेः परः पठितः अतः तत्र मित् नास्ति योऽयं धातुः स्मृ चिन्तायाम् इति अग्रे पठिष्यते स एव धातुः अत्र अनुदितः मित्वार्थम् आध्याने अर्थे मित् भवति भिन्ने अर्थे मित् न भवति चिन्तायां पठिष्यमाणस्य आध्याने मित्वार्थोऽनुवादः अर्थः उक्त एव आध्यानं किं भवति उच्यते आध्यानम् उत्कण्ठापूर्वकं स्मरणम् आध्यानम् अपि स्मरणं भवति परन्तु अस्मिन् स्मरणे उत्कण्ठा विशेषो भवति
उत्कंठा पूर्वकम यत् स्मर्यते तद भवति आध्यानम। अब सामान्यतया यत् स्मरणम तद भवति स्मरणम चिंतनम स्मृति चिंतायाम। यत्र आध्यानम अस्ति तत्र मित्वात् णौ उपधा ह्रस्वो भवति। किम रूपम भविष्यति स्मरयति अन्यत्र अन्यस्मिन् अर्थे स्मारयति। अन्यानि रूपाणि तो लटि स्मरति लिटि सस्मार सस्मरतु सस्मरुः लुटि स्मरिता लिटि स्मरिष्यते स्मरिष्यति लोटि स्मरतु लङि अस्मरत विधिलिंगि स्मरेत आशीर्लिंगि स्मर्यात् लुङि अस्मारीत लिंगि अस्मरिष्यत। अयम स्मृ धातुः ह्रस्वरिकारान्तः वर्तते अतः अयम अनिट वर्तते। शेट नास्ति दीर्घऋकारान्ताः शेटो भवन्ति ह्रस्वऋकारान्ताः अनिटो भवन्ति। ऊदृढि दन्तैर् यौति रूक्ष्णु शिंष्णु नुक्षु स्विडिंग श्रीभि ब्रिंग भ्रीं भ्यां च विनयिकाचो जन्तेषु निहताः स्मृताः। तत्र ह्रस्वरिकारः न पठितः दीर्घरिकारः पठितः अस्ति। अतः यथा डुक्रीकरणे अनिट् तथैव अयमपि अनिट् वर्तते। अनिट्त्वात् इडागमः भवति लृटि लकारे लिङि लकारे च ऋडिध्यनोः स्ये इति सूत्रेण स्ये प्रत्यये बलादेः अर्धातुकस्य स्य इत्यस्य इडागमो भवति। ऋडिकारान्तात् परस्य हन् धातोश्च परस्य यथा हन् धातुः हनिष्यति अहनिष्यत् तथैव स्मृ धातुः स्मरिष्यति अस्मरिष्यात्। स्मरिष्यति त्वां न स बोधितोऽपि सन् कथां प्रमत्तः प्रथमं कृतामिव। अभिज्ञान शाकुन्तले शकुन्तलायै शापः दुर्वाससः त्वां न स्मरिष्यति न अभिज्ञास्यति न परिचेष्यति। किंतु लुटि लकारे इडागमो न भविष्यति। अतः लुटि लकारे रूपम भविष्यति स्मर्ता स्मर्ता स्मर्तारौ स्मर्तारा तासेह नास्ति इडागमः स्यस्य इडागमः अस्ति। एवमेव लुङि लकारे अपि सिचः इडागमो नास्ति। अतः लुङि लकारे रूपम भविष्यति अस्मार्षीत्। इदं संशोधनं कार्यं लुटि स्मर्ता लुङि अस्मार्षीत् लृटि लृङि च स्यस्य इडागमे स्मरिष्यति अस्मरिष्यत्। ध्यातव्यम्। चिंतायां पठेष्यमानस्य आध्याने मित्वार्थोऽनुवादः आध्यानम् उत्कंठापूर्वकं स्मरणम्। आध्याने अर्थे मित् भवति स्मरयति आध्यान भिन्ने अर्थे मित् नास्ति अतः स्मारयति इति रूपं भवति। अग्रे द्विविदारणे अयं दीर्घऋडिकारान्तः धातुः अस्ति। दृढि अत्र ऋडिकारः दीर्घः अस्ति अयं सेट् भवति। द्विविदारणे इति क्रियादेः अयम् अनुवादः अयम् अपूर्वः धातुर्नास्ति अपितु क्रियादिगणे द्विविदारणे इति पठिष्यते तस्यैव अयं मित्वार्थम् अनुवादः अस्ति। अतः भये अर्थे द्विधातोः णौ उपधा ह्रस्वे किं रूपं भविष्यति दरयति दृणन्तं प्रेरयति दरयति भये अर्थे। अन्येषु अर्थेषु धारयति इत्येव भयात् अन्यत्र धारयति। रूपाणि तु तान्येव भविष्यन्ति यानि क्रियादिगणे वक्ष्यन्ते। भुवादिगणे पाठात् शप् न भविष्यति यतोहि अयम् अपूर्वो धातुर् नास्ति अपितु क्रियादिगण पठितस्य अनुवादः अस्ति। अतः क्रियादिगण पठितस्य यानि रूपाणि तान्येव अस्यापि रूपाणि। अत्र पाठः केवलं मित्वार्थः तेन
भये अर्थे मित्वात् णौ उपधाहरस्वे दरयति इति रूपं भयात् अन्यत्र धारयति मित्वा भावात् रूपम् धात्वन्तरम् एव इदम् इति मते तु दरति इत्यादि अत्र मतान्तरम् अपि वर्तते केचन आचार्याः वदन्ति अयं धातुः अनुवादः नास्ति क्रियादिगण पठितस्य अपि तु सः धातुः पृथक् अयं भ्वादिगण पठितः पृथक् वर्तते यदि पृथक् वर्तते तर्हि अस्य शपि विकरणे तानि रूपाणि भविष्यन्ति दरति लटि ददार ददरतुः दद्रतुः द्विविधं रूपं वक्ष्यते अग्रे श्रीद्रिप्रां ह्रस्वो वा इति ह्रस्वेन ऋच्छत्रिताम् इति गुणेन च गुणपक्षे ददरतुः ह्रस्वपक्षे दद्रतुः इति अग्रे दरिता दरिता वृतो वा इति इटः इकारस्य दीर्घविकल्पेन दरिष्यति दरिष्यति दरतु अदरत दरेत दीर्यात अदारीत अदरिष्यत इत्यादि अदरिष्यत अदरिष्यत वृतो वा इति विकल्प इतः दीर्घविकल्पेन केचित् घटादौ अत् स्मृ द्रि त्वर इति सूत्रे च द्रि इति दीर्घस्थाने ह्रस्वं पठन्ति केचित् वदन्ति एवं धातुः दीर्घान्तो नास्ति अपितु ह्रस्वान्तः वर्तते यथा स्मृ आध्याने इति ह्रस्वान्तः तथैव अयमपि ह्रस्व ऋकारान्त एव न तु दीर्घ ऋकारान्तः तदा अयं सेट न स्यात् ह्रस्व ऋकारान्त पक्षे अनिट् भवेत् तन्न इति माधवः परन्तु आचार्येण माधवेन एतस्य मतस्य खण्डनं कृतं यत् इदं नोचितं कुतः यदि अत्र ह्रस्वः स्यात् तत्र क्रियादौ दीर्घः स्यात् तदा ह्रस्वस्य दीर्घस्य उभयविधस्य धातोः विद्यमानत्वे सति श्री द्रि प्रां ह्रस्वो वा इति सूत्रेण द्रि धातोः विकल्पेन ह्रस्व विधानं किमर्थं भवेत् श्री द्रि प्रां ह्रस्वो वा इति सूत्रेण किं क्रियते तत्र पठितानां धातूनां दीर्घस्य ऋकारस्य स्थाने ह्रस्वः ऋकारः आदिश्यते तद् ह्रस्व विधानं व्यर्थं भवेत् यतोहि अत्र ह्रस्व ऋकारान्तः पठितः अस्ति इति भवन्तः मन्यन्ते तत्र दीर्घ ऋकारान्तः अपि पठितः अस्ति क्रियादिगणे उभयविधौ पाठ उभयविध पाठसत्वेन उभयविधानि रूपाणि यदा सिद्धानि भविष्यन्त्येव तदा ह्रस्व विधानं व्यर्थम आपद्येत अतः ह्रस्व विधान सामर्थ्यात् विकल्पेन विकल्पेन ह्रस्व विधान सामर्थ्यात् इदं ज्ञायते यत् ह्रस्वान्तः द्विधातुः नास्ति तत्रापि दीर्घान्तः एव अत्रापि दीर्घान्तः एव अतः अयं तस्यैव अनुवादः न तु अयम् अपूर्वो धातुः इति माधवाचार्यस्य मतं भवतु अत्रैव पाठविरामो भवतु ओम शांति शांति शांति।